कालभैरवाचकं देवराजसेव्यमानपावनाङ्गिपङ्कजं यानयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं कासिकापुराधिनादकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परम् नीलकण्ठमीप्सितार्धदायकं त्रिलोचनं कालकालमञ्जुजाक्षमक्षसूलमक्षरं मच्छा कासिकापुरादिनादकालिभैरवं भजे सूलटङ्कपासदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम्

कर्मपोसमोचकं सुसर्मोभिताङ्गमण्डलं कासिकापुराधिनादकालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनासनं करानदं सभीषणम् कासिकापुराधिनाद भजे अट्टहास दृष्टिपातनस्तपापजालमुग्रनाशनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ भजे भूतसङ्घनायकं विशालकीर्तिदायकम् कासिवासिलोकपुण्यपापशोधकं विभुं नीतिमाकोविदं पुरातनं जगत्पुजं काशिका पुराधिनाथ कालभैरवं भसे कालभैरवाष्टकं पठन्ते मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहधन्यलोकगोपतापनाशनम्